मन्वसत कृष्णगृहिण्या गुणगणाणमनुगत्य हरिण्यो गोपिका इव विमो कुन्ददामकृतकौतुकवेशो गोपगोधनवृतो यमुनायां नन्दसूनुरनघेतववत्सो नर्मदा प्रणयिनां विजहार मन्दवायुरूपवात्यनुकूलं मानयन्मलयजस्पर्शेन वन्दिनस्तदुपदेवगणाये वाद्यगीत बलभिः परिबभ्रो व्रजगवां यद् गध्रो वन्द्यमानचरणः पथिवृद्धैः कुरसगोधन मुपोह्य दीनान्ते गीतवेणुरनुगेडित उत्सवं श्रमरुचापि दृशीनाम् उन्नयन् खुररजस्फुरितस्रक् दित्सयैति सुहृदाशिष एष देवकी जठरभूर् राज मदविगूढितलोचनैः मानदस्वसुहृदां वनमाली बदर पाण्डुवदनो मृदुदण्डं मण्डयन् कनककुण्डललक्ष्म्या यदुपतेर्विरदविराजविहारो यामिनीपतिरिवैसदीनान्ते मुदितवक्त्र उपयाति दुरन्तं मोचयन् व्रजगवां दिनतापम्। श्रीशुक उवाच एवं व्रजस्त्रियो राजन् कृष्णलीलानुगायति रेमिहसो तच्चित्तान् तन्मनस्का महोदयाः। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वृन्दावनक्रीडायां गोपिका युगलगीतं नाम पंचत्रिशोत्सवः। श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमा बोलिए श्री रास रासेश्वर भगवान की जय। वृंदावन बिहारी लाल की जय। भक्तवत्सल भगवान की। ओम नमो भगवते वासुदेवाय। अथ षट्त्रिंशोऽध्यायः। श्रीशुक उवाच अथ तर्यागतो गोष्ठमरिष्ठो वृषभासुरः महीं महाककुत्काय कम्पयन् कुर्विक्षतां रम्भमाणाकरतरं पदा च विखिलन् महीं उद्यम्य पुच्छं बभ्राणि वसाणाग्रेण चोद्धरन् किञ्चित् किञ्चित् कृचिन्मुत्रन् मूर्तयन् स्तब्धलोचना यस्तनिर्हातिदेनाङ्गनिष्ठुरेण गवां नृडां पतन्ति कालतो गर्भा स्रवन्ति स्म भयेन वै विवसन्ति गणा यस्य ककुत्मचलशङ्कया तं तीक्ष्णशृङ्गवद्वीक्ष्य गोप्यो गोपास्तत्रसो पशवोद्दुर्भीता राजन् तत्सन्त्यज्य गोकुलं कृष्ण कृष्णेति ते सर्वे गोविन्दं शरणं ययो भगवान् अपि तद्वीक्ष्य गोकुलं भयद्विद्रुतं मा भैष्ठिति विराधास्य वृषास्त्रमुपाह्वयत् गोपालैः पशुभिर्बन्ध त्रासितैः किम सत्तम बलदर्पमाहं दुष्टानां तद्विधानां दुरात्मनाम् इत्यास्फोट्याच्रोरिष्टं तल्लब्धेन तलशब्देन कोपयन् संख्युरस्य भुजाभोगं प्रायार्स्यावस्तो हरि सोप्ययं कोपितोरिष्टः प्रेणावनिवल्लिखन् उच्छ्रपुच्छ्रमघन्मेघा रुद्धा कृष्णमुपाद्रवत् अग्रण्यविसारणघ्नः स्तब्धा सकलोचनोच्युतं कटाक्षिप्यावतुर्णमिन्द्रविन्दोर्सनिर्यथा रेत्याशङ्गयोस्तम्भ अष्टादशपतानि स प्रत्यपो वा भगवान् गजः प्रतिगजं यथा स्वबुद्धो भगवता पुनरुत्थाय सत्वरः आपतत्रिवस्तन् सर्वाङ्गो निःश्वसन् क्रोधमुच्छिता तमापतन्तं सनिगृह्य शृङ्गयो पदा समाक्रम्य निपात्य भूतले निष्पीडयामास यथा द्रमम्बरं कृत्वा विषाडेन जगान सोपतत् अश्रीग्वमन्मूत्रशक्रेत् समुत्सृजन् क्षिपंश्च पादा ननवस्थिते क्षणा जगाम कृच्छ्रं निरृतेरथक्षयं पुष्पैः किरन्तो हरिमीडिरे सुरा
एवं ककुद्मिनं हत्वा स्तूयमाना सुजातिभिः विवेश गोष्ठं सबलोगोपीनां नोत्सवा अरिष्टेने ते दैत्ये कृष्णेनाद्भुतक्रमणा कंसा यथा भगवान् नारदो देवसरसना यशोदाय हस्तां कन्यां देवख्या कृष्णमेव च रामं च रोहिणीपुत्रं वसुदेवेन बिभ्रता निस्तौ स्वमिन्द्रेण देवयुयाभ्यां ते यथा सम्यतत् भोजपतिगोपात् प्रचलितेन्द्रियः निषादमजमादत्त वसुदेव सिंहांस्य निवारितनादेन तत्सुतमत्तमात्मना ज्ञात्वा लोमयी पाशैर्मबन्ध सह भार्य प्रति आते तो देवर्षौ कंस आभास्य केशनं प्रेषयामास अन्यतां भूता रामकेशव ततो मुष्टिकचाडूरस्ततश्लोक शत शलतोषगलादिकान् अमात्य हरिस्तापश्च समाहूय भोजन भुवो निशम्यताम् एतत् वीरचाणुर्मुष्टिकवृन्द प्रजेगलामात्य सुन्दमान्दविदुदेव्यां कृष्णतोमय्यं मृतो किलदर्शदा भवत्यामेव सम्राप्तो नेतां मल्ल्या मचाक्रियन्तां बुधा मल्लरकृपतिष्ठता पुरा जनपदादिभ्यं परिसः पश्यन्तु सर्वे पश्यन्तु स्वैरसंयोगं महापात्रपत्वयाचमत्ररत्वायुर्मनीयवतां त्रिपाशकुलयापीठोदयितेन ममाडितो वरपितां यागश्चतुरस्यामिताविधि विष्णुपशं वेदान्भुजराजपीठुसंज्ञाप्य इत्याज्ञाप्यार्थतन्त्रज्ञाहुयदुपुङ्गमदित्पावण्णपात्रपत्रो तत्रो क्रूरमुवाचः भो भो धानपते मय्यप्रतामत्रिदातमान्यस्तत्मचयितमोवितते भोजविष्णुसो अधस्वादमासदा सौम्य कार्य गौरव साधनम इतेन्द्र विष्णु स्वार्थ स्वार्थमभ्यकटं विभो गच्छन तत्रं तत्रस्ताबानगदन्दुभे आसाते आसाते ताव्यानेन रथेनानेमाचिरम् निशिष्ट अखिल ते मृत्युर्देवैर्वैकुंठ वसंसरै दावनय समगोपै नंदादय सांपायनि गाते सिंहानितौ कालपंकेन हस्तिनौ यदि भुक्तौ ततो मल्लैर्घातै वेद्युतो तमैतयो निहततयो स्थान बचते पुरोगनांत बंधु निहस्यामि निसम विष्णु भोजदासारहान चालू है यद उग्रश्रेणं च पित्रं स्थवीरं राजकामुकं तद्भ्रातरं देवकं च ये चान्य विश्व मम ततश्चैसा मयि मित्र भविति नष्टकंटकाजरासंधो मम गुरुर्द्विविदो दैतः सखा शंबरो नरको बाडो मय्येव कृतसौहृदा तैरहं सुरपक्षीयान् हत्वा भुक्षे महिं नृपान् एतज्ज्ञात्वा न क्षिप्रं रावकृष्णाय विहारभकौ धनुर्मखनिरीक्षार्थं दष्टो यदो पुरस्त्रैवं श्री अक्रूर उवाच राजन् मनीषितं सम्यक् तव स्वावद्यमार्जनं सिद्धिसिद्ध्यो समं कुर्यात् दैवं हि फलतस्साधनं मनोर्थान् करोत्युच्चैर्जनो दैवतानपि उच्यते हर्षोकाभ्यां तथाप्याज्ञां हरोमिते सुक्वाचे मादित्साक्रमणित् मन्त्रिणश्च विसृज्य सः प्रवेशगृहं कंसस्तथा क्रूरः स्वमालयं स्वस्ति श्रीमद्भागवते महापुराणे पारमस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूर संप्रेषणं नाम षट्त्रिंशोत्सवः श्री कृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो। ओम नमो भगवते वासुदेवाय। सप्तत्रिंशोऽध्याय। श्रीशुक उवाच केसी तुत्कंस प्रहिता खुरैर्महि महाहितो निर्जरयन् मनोजभा षडावतुधा ब्रह्मान् संकुलं कुर्वन् समोहेसितभीषिताखिला विशालनेत्रविटासकोटरो बृहद्गलो नील महामुदोपमा सुद्रास्य कंसितं जिगीर्ष्वर्जं जनन्दस्जगां कम्बयान् तं द्रास्यन्त भगवान् सुगोकुलं तद्वै सतिर्बालविगुणितामुदम् आत्मानमाजपर्यन्तमग्रणीरूपाभयत्स विदनन् मृगेन्द्रवत् शतं मुखेन खं निपन्निव्याभ्यात्र भवत्यमर्षणा जगानपद्भ्यारविन्दलोचनं दुरांश्चण्डश्च बोधव्रत्यः तद्वञ्जलीयात्मरोक्षजोरुषा प्रगृह्यदोभ्यां परिविध्यवादयो सावज्ञमुत्सृज्य धनुसदान्तरे थोर्गं ताक्षपुत्रो व्यवस्था सलब्धसंयमृद्धोरुषा विदयकेसितर्षाद्धपद्धतिं तोप्यसभक्त्रे वञ्जमुत्रं स्मयन् प्रवेशमास यथोर्गं मिले भगवत्भुजस्पृशस्ते ते केशिनस्तप्तमयस्पृशो यथा बाहुशतदेहगतो महात्मनो यथा मयः संभृशे संबबधे उपेक्षिता स्मेधमानेन सकृष्णबाहुना नृतवाप्यूश्चरणांश विक्षिपन् विष्णगात् प्रभृतलोचनपवात्लेणं विसृजत्स्यतो विशो तदेतकर्कटो फलोमवात्सो व्यपोरक्रापृश्यभुजं महाभुज विस्मतो यत्न महारिश्रोत्समयी प्रसोनपरसैर्विशद्भिरीडिता देवर्षिरूपसंगम्य भागवतप्रवरो निपकृष्णमक्लिष्टकर्माणां स रहस्य ददभासत कृष्ण प्रेम्यात्मनियोगस्दग्धीश्वरपश्लेकवागिलावस्तात्परं प्रभो महात्मा सर्वभूतानाम् एको ज्योतिर्विदिशां गुडो भूः स्वयचक्षुमहापुरुषीश्वरात्मना स्मात्श्रया पूर्वं माया सजय पूर्वान्तरिता सत्यगंगलाजितस्य यस्वतीश्वरा सतमुदरभूतानां प्रमथ रक्षसां तीर्णमनाशय सतनां रक्षणाय च दृशाते नीतवदैतो लीलयायां कृतेसे हे शितस्सन्त्रस्तस्तात्यञ्जन्तनिमिषादिवं चारुणं मुष्टिकं
चैव मल्लान्यासस्त्रं कसंचनितं दक्षपटस्वतो ते बिर्भोत्स्यानुसकभैमनाडं नरकस्य पारिजातपर्णमिन्द्रस्य पराजयम् इन्द्रस्य पराजयं वद्वां वीरकन्यां वीरशुक्लादिरक्षणं मृगसपूक्षं पापतुराकं जगत्पतिनस्य मन्दकस्य परिणातनं मणेः आदानं सभार्ये अमृतपतुर्पदानं च ब्रह्मस्य स्वादमतापुटुकस्य पदं पश्चात् कस्पुर्यासतिपरं दन्तपुत्रं चेतश्च माकृतौ याञ्चानि वीर्याणि द्वारकामवसनं प्रतः भवान् कर्ताद्रमुख्यमदाङ्के हनकविर्भूर्वि यत्ते कौलुपस्य क्षपैष्णो मुस्य वै कक्षोहिणीनां निद्रा निधनं द्रक्ष्यार्म्यर्जुन सारथे विशुद्धविज्ञान घनं स्वसंस्थया समाप्त सर्वार्थममोघवाञ्छिता स्वतेजसा नित्यनिवृत्तमाया गुडप्रवाहं भगवन्तमीमये त्वामीश्वर्यं स्वाश्रयमात्ममायया विनिर्मितासे शविशेषकल्पनम् क्रीडार्थमद्यात् तमनोस्य विग्रहं नतोऽस्मि दुर्यं यदुवृष्णिसात्वताम् श्रीशुक उवाच एवं यदुपतिं कृष्णं भागवत प्रभुरो मुनिः प्रणिपत्याभिगनुज्ञातो ये उददर्शनोत्सवा भगवान् गोविन्दोत्वाकेशन्माहव्यपसुनपालयत्पालै प्रीतैर्व्रजसुखालवा एकदाते पसुनपालश्चार्यन्तोद्रिसानुसो चक्रुनिलायते क्रीडाश्चोरपालापदेशदात्रासनवति चौडाः पालश्च कतिचिन्नृप मेषा इत्यास्त्रयेऽपि चिरन्तु कोदोपयावत् पुत्रो महामयव्योमो कोपालवेषधिक् मेष इत्तानपुपात्रय चरुतो भवन् दैदं दीक्षपतिदं निदं बासुरा श्लियम्बितदेवद्वारं चतु पञ्चावशेषदातस्य कर्म विज्ञा कृष्णाश्रदास्तां कोपान् नयन्तं मुद्राचक्रं हरिरवौजसजमृपास्तगिरीन्द्र सिद्धं सद्गिरीन्द्र शतशम्बलीक्षन् विमुक्तमात्मानं नासकृत ग्रहणात्तुरा तम निगृह्याद्भ्यां पातित्वमहितलिपस्नां दिव्यदेवानां पशुमारममारेत् गुडिपिधानां गुहापिधानं विदयपुपांसि निस्सारे कृच्छतः स्तूयमानः सुरैर्दोपैः प्रवेश स्वकोकुलं स्वस्ति श्रीमद्भागवतं प्रियते श्रुतं भगवानपि सम्प्राप्तुर्मां क्रूरय नृपर्थेन रथेन वायुवेगेन कालिन्दमगवाञ्छिनिं ततोपशुबाणीं मृष्टं वृक्षसन्नमुपरिजय श्रमवृतमाविशत् अगुरस्तामुपातनवृषचतुरोपरि कालिन्दमृतकामन्त्रिष्णानमितिपदा वृषचन्द्रलय सर्पान् ब्रह्मस्नातं तयैव ददृशे क्रूरौ रामकृष्णौ समन्वितौ तौ रथस्थौ गतमेव सुन्नतमानगदुन्दभिः स्तर्हि स्वित्सन्दने सतो इत्युन्मज्य व्यचष्ट च सः तत्रापि च पूर्वयथा पूर्वमाश्रमुरेव सहस्रन्याम च तर्शनं यर्मेषां ललितयोः व्यस्तराक्षतमानमयीश्वरं सिद्धचारणं गन्धर्वैः असुरैः नत कंधरैः सहस्रशं देवं सहस्रपणं बौलिलं लाम्बरमिश्वसेतं सुखं शेषमस्तिरं ततोस्तसुपतिगणसामितकोशवासं पद्मारुणेक्षणं चारुप्रसन्नमन्दं चारुहासनिरीक्षणं शुभ्रो सुन्नुपूर्णसं चारुकर्णं च कपोलो कपोरुणाधनं प्रतिम्बिवृजं मुत्तुङ्गा सोरस्थलस्त्रियं गण्डभुज कम्बुकण्डं निमग्नाभिं मत्पल्लवोदरम् बृहत्कटितथा श्रोणीकरध्वोद्वृण्यान्वितं तुङ्गकुद्रात् फारुखनखव्रातब्दीधिर्व्रतं सुमहार्मणिमृद्व्रातकिरीट कटकाङ्गदैः विराजमानं पतं करं शङ्खचक्रगदाधरं सुनन्दनन्दप्रमुखैः प्रार्षदैः शृङ्गादिभिः प्रह्नादनादपशुभैः प्रभुैः भातुतोत्तमैः श्रियापुष्टकिराकान्तिकरीत्या तुष्टेयलोर्जया विलोक्य सुभृशं प्रीतो भक्त्या प्रमयायुतः गिरा यद्गद्गद्गदयास्तौ शीतसत्मालम्ब्य सात्वतः चारुन्यारुगं चारुचङ्घायुगलसंयुतं नवाङ्गुलीयाकुल्यै गुष्ठदलैर्विलसत्पादपङ्कजं सूत्र हारनूपुरकुण्डलैः श्रीवत्सवक्षसं राजितकौस्तुभं माल्यं सुरेशे ब्रह्म रुद्रादेनभविष्यद्दुजोतमिस्तमयामानं प्रभाविर्वज्रोज्भिरदात्मलमात्मभिः रमलात्मभिविद्या विद्याशक्त्या मह्या च निसेवितं लोकसुप्रसमृद्धो भक्त्या ब्रह्म्यामुदा युता हृष्यत्तनूरुहो भावप्रक्लिस्ना परिक्लिन्नात्मलोचना इरागद्गदयास्तौ शेत्सत्वमालम्ब्य सत्वतः प्रम्योर्धनाविताक्ताञ्जलिपुटासनैः स्वस्ति श्रीमद्भागवते महापुराणे पारमस्यां संहितायां दशमस्कन्धे पूर्वार्धे क्रूरप्रतीयाने एकोनचत्वारिंशोत्सवः श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। चत्वारिंशोत्सवः श्रीअक्रूर उवाच नतोऽस्म्यहं त्वाखिलहेतुहेतुं नारायणं पूरुषमव्ययम्
पुरुषमाद्यमव्ययम् यन्नाभिजाता दरविन्दकोशात् ब्रह्मा विरासीत् यत एष लोका भूस्तोयमग्नि पवनखमादिर् महानजादिर्मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे ये तवस्ते जगतोऽङ्गभूता नैते स्वरूपं विदुरात्मन्मनस्ते हृद्यादयो नात्मतया गृहीता अजोऽनुबद्ध सुगुणैरजाया गुणात् परं वेदनते स्वरूपम् त्वां योगिनो यजन्त्यद्धा महापुरुषमीश्वरं साध्यात्मं साधभूतं च साधिदेवं च साधवा त्रय्या च विद्या केचित् त्वं न वैतानिका द्विजाः यजन्ते ततै यज्ञै नानारूपामख्या एके त्वमखिल कर्माणि सन्न्यस्योपशमहं गताः ज्ञानो ज्ञानज्ञेन यजन्ति ज्ञानविक्रमण्ये च संकृता किं विधना वितेन च यजन्ति त्वमयास्त्वं विभूर्मतेकमूर्तिकं त्वां विनेव मानिस्वकितेर्मार्गेण शिवरूपेण ब्रह्मचार्यविधेन भगवन् सम्पास्ते सर्वे उपजन्ति त्वां सर्वदेवमीश्वरं येऽप्यन्यदेवता भक्ता यद्यप्यन्यधिया प्रभो यथाति प्रभातजा प्रजन्यापुरिता प्रपुरुषन्ते सर्वतः सिद्धो तद्वदां गतिवनः सर्वसमिति भ्रातः प्रकृते भवतः प्रकृतेर्वणः तेषु हि प्राकृतः प्रोता ब्रह्मा आब्रह्मस्थावरादयः तुभ्यं नमस्ते स्वविषक्तदृष्टये सर्वात्मने सर्वधियां च साक्षिणे गुणप्रवाहो यमविद्यया कृता प्रवर्तते तेव तृतीयगात् अग्निर्मुखं ते वनिरङ्घ्रिणीक्षणं सूर्यो नभो नाभिरथो दिशश्रुति द्यौका सुरेन्द्रास्तव बाहोर्णवाः कुक्षे मरुत्प्राणबलं प्रकल्पितं रोमाणिवृक्षो शधया शिरोरुहा मेघा परस्यास्ति नखा नितेद्रया निवेशनं रात्र्यहनी प्रजापतिर्मेढ्रस्तु वृष्टिस्तव वीर्यमिष्यते त्वय्यव्ययात्मन् पुरुषे प्रकल्पिता लोका सपाला बहुजीव यथा जले सञ्जिहते जलौकसो प्युदुम्बरे वामसकानो यानि यानि हि रूपाणि क्रीडनाथं विवर्षितैरामृष्टसो लोकामुदा गायन्ति ते यसा नमः कारणमत्स्याय प्रलम्ब्याधिरजाय च हर्षिणे नमस्तुभ्यं मधुकैटपमृत्यवे पूर्वपाय बृहते नमो अन्तर्धारिणे चित्तुद्धारविहाराय नमः सुकरमूर्ते नमस्तेऽद्भुतसिंहाय साधुलोकभयापः वामनाय नमस्तुभ्यं क्रान्तित्रिभुवनाय च नमो भूभुवनां पतगे दृप्तनक्षत्रनच्छिदे नमस्ते रघुवर्याय रावणान्तकाराय च नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नायानिरुद्धाय सात्वतां पतये नमः नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने म्लेच्छप्रायच्छत्रहन्ते नमस्ते कल्किरूपिणे भगवन् जीवलोकोऽयं मोहितस्तव मायया अहं ममेत्य सद्ग्राहो भ्राम्यते कर्मवत्मसु अहं चात्मात्मजागार दारार्थ स्वजनादिशो भ्रमामि स्वल्पकल्पेषु मूढा सत्यधिया विभो अनित्यानात्मदुःखेषु विपर्यमतिर्यहं द्वन्द्वारामस्तमोविष्टो न जाने त्वात्मनः प्रियं यथा बुलो जलं हित्वा प्रतिच्छन्नं तद्वयि अभ्येतदृष्टां वै तद्वाहं प्रामुखं नोत्सहिं प्रपृति कामकरहस्त हतं मनः रोद्धुं प्रमातिर्भिश्चाक्षिर्ह्रियमाणस्मितस्तथा सोऽहं तवाङ्गृपगतोऽस्मयसतां तुरापं तच्चाप्यहं भवदनुग्रहीष्मन्ये
पुंसो भवेत् यर्हि संसरणापवर्गस् त्वय्यब्जनाभसदुपासनया मतिः स्यात्। नमो विज्ञानमात्राय सर्वप्रत्यय हेतवे पुरुषे सप्रधानाय ब्रह्मणेऽनन्तशक्तये नमस्ते वसुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो। ओम स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरस्तुत्रनामत्वांशोत्सवः श्रीकृष्णार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय थैकचत्वारिंशोत्सवः। श्रीशुक उवाच स्तुवतस्तस्य भगवान् दर्शित्वा जले वपु भूय समाहरत् कृष्णो नटो नाट्यं वात्मनः सोऽपि चान्तरितं वीक्ष्य जलातुं दुन्नं जलान् दुन्मज्य सत्वरः कृत्वा जावस्यकं सर्वस्मितोदरत्मागतमत्तं पृच्छत् ऋषिकेश किं त्वदेष्टमिवादवतं भूमौ व्यतितो ये वा तथा त्वां लक्ष्यामि सकृवाच पृथ्व्यानि यवान्ति भूमौ व्यति वा जले त्वयि तानि किं दृष्टं विपश्यताद्भुतानि सर्वाणि भूमौ व्यति वा जले त्वं तु त्वानुपश्यतो नं किमे दृष्टपितवादवतं त्वानोदयामास्तन्द्रं कान्दनीस्तं रामने यत्र रामकृष्णं नैवं दिनान्ते मार्गे जामृजनारावस्तत्र वसुदेवस्तं वीक्ष्य वृत्त्या दृष्टिं चादावत् व्रजौकसस्तत्र गोपाग्दयो ग्रतः पुराणवनम पुरोपवनमासादिप्तक्षन्दोपतस्थिरतान् समेत्या भगवान् अक्रूरं चिदीश्वरकृत्वा पर्णा प्राणी प्रस्थितं बृहसन्निव प्रहार भवान् भविष्यतामग्रे शय शहयानपुरीं गृहामि वयं तथा द्विहावमुच्याथ ततो द्रक्ष्यामहे पुरीमक्रूरुवाचनां बुद्ध्यां प्रीता पृक्षेपुत्रां प्रवोत्तुक्तमनार्चिमां नतृकृतं देवत्सवल्ला भक्तवत्सला आगच्छयां केहन्यस्थानान् सनाथान् कुर्वधोक्षज साग्रजा सुगोपालिसुद्भिश्च सुतमा पुनीः पादरसाग्रहान्नोपगृहमेदिनां यच्छो चेनानुतृप्यन्ति पितरः साग्र्यसुरा। अब निज्ञाघ्री युगल मासिक श्लोक्यो बलिर्मानेश्वरमितुलबलेभ्य गतिं चैकान्तं तो या आपस्तेङ्घ्र्यवने जनयंस त्रीलोकान् चुचये पुनन् सरसा सद्दया सर्वाश्रयाताः सकलात्मजाः देवदेव जगन्नाथ पुण्यश्रवणकीर्तनयुदुत्तमत् तोत्तमत् श्लोक दारे नमोस्ते। श्री भगवान् उवाच यास्य भवतो गेह महमार्य समन्वितः चक्रदुहं यथा त्वा त्रिस्य सुरपरिं सुकुवाच मुक्त्वा भक्तो सुक्रूरमिन्नायव पुरीं भ्रष्टकस्याय कर्माविद्याक्रम्य पुत्रः अथा पराण्य भगवान् कृष्णं सकर्षणान् पितरपुत्रान् प्राविशत् गोपैर्दृक्षोपरिवारितः ददर्शतां स्फाटिकदुङ्गगोपुरद्वारां बृहद्धेमकटा पाटतोरणां ताम्रारकोष्ठां परिखाधुरा सदा मुद्यानरम्योपवनोपशोभितां सौवर्णे शृङ्गाटकम्यनिष्कुटैः श्रेणीयसाभिर्भुवनैरुपस्कृता वैदूर्यवज्रामलनील विद्रुमैर्मुक्ता हरिद्भिर्वलभिः सुवेदिषु जुष्टे सुज्वालामुखरन्ध्रकुट्टिमे स्वाविष्टपारावत बर्हिनादितां संसिक्तरथ्यापचरणमार्गचत्वरां प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम् आपूर्ण कुम्भैर्दधिचन्दनोच्छितैः प्रसूनदीपावलिभिः सपल्लवैः सवृन्दरम्भाक्रमुकैर्यदेदुभिः सुलङ्कृता द्वार्घासपट्टिकैः सबल्लवै तां सप्रविष्टो वसुदेवनन्दनौ कृतौ वयश्चैर्नदेव्रतं नादृष्टं समीयुस्त्वरितः परस्त्रियो हर्म्याणि चैवारुर्निबोत्सका काश्चित् पपरिज्ञधृतवत्सभूषणा विस्मृत्य चैकं युगले स्वधा पराकृतैकपत्रश्रवणैनुपुरा नङ्क्ष्वादिदयं त्वत्पराशुलोचनमस्तन्यकास्तपदाय सोत्सवापज्यमाना कृतोपमज्जिनः वन्वन्य उत्थाय निशम्ने स्वनं प्रपायन्त्योर्ध्वमपोह्य मातरः मनंसि मनास्ता समुद्रोल्लोचना प्रागल्पलीलास्तावलोकने जारमत्तद्विरेत कृपक्रम शाम तद्रक्षीरमणात् सोन्नोत्सवं दृष्ट्वा मुहुश्रुतमनुद्रुतचेतसस्तं तत्प्रेक्षणो सुधो क्षणलब्धमानाः आनन्दमूर्तिमुपगीय दशाब्दलब्धमृष्यत्वचो जौरनन्तमरिन्दमाघिं
प्रसाद शिखरारूढ़ा प्रत्युत्फुल्लम कामजा प्रसन्न सौम्य से प्रथमावलके सपदक्षे सोदपात्र जगत उपमाय निधामनुर्चो प्रमुदास तत्र तत्र विजात्या उदो पौराहो गोप्यस्तपक विचरण महता या हेतान पसंदिर लोकमय उत्सव रचकम मंजिताय तटकार मुदाकृत दुराटपा संसदोत्ता धौतान्युत्तमानि च देहावयो समस्तान्यंग वासांचरहतो वासांसिचरहतो भविष्यति परम ध्येष्यो धातुस्ते नात्र संशया सयातो भगवता प्रमुणे सवताक्षय ये साक्ष्य वंशा प्रप्रतोरागे समुद्रमाय सन्मेद वासंत्रम वर्गे गिरिवने चरापरिषतमुद्भत्वा राजधर्म्याणमधि भीप्सथा दासबाल सवैव अमरातमिति जीवी शिवाय वर्णन निगृणते तो बंदे त्रम तम राजकुलानि वै एवं गतमानस कुबता देवी श्रुता सकराण्य सगा कदा कायादपात यत्सान जीवना सर्वेवास कोशवसिजित वै दुर्भो सर्वतोबार्कम संजग्रेच्युत वशतोच्च स्मत्प्रिय वस्त्र कृष्ण संघर्षणादिशेषणा दत्तकोपि विशेषजबुकन कानिचेत तस्कुबायका प्रीतस्तस्योर्वे सबकल्पयत्वितित्रर्थै मण्डैश्चैलैरेराकल्पयि रूपता नानालक्षण वेशाभ्यां कृष्णामुरे जतो सुलंकृतो मालकजो परमणि वसते धरौ तस्य प्रसन्नो भगवान् व्रातात् स्वरूपेमान वर्षं च वर्मया श्रीं च परिमालोके बलैश्वर्य स्थितियं ततस्ताम्न भवनं बालाकार सजगमतो तो दृष्ट्वा सुबुद्धाय लवरिषजाभुजदेवरासरवारी पद्यवचार्य चाध्यर्हणादिभिः उषां जानुग्रहश्चोकर्षिगदात्मल्वेने पुनर्विराहनाचारत्वं च प्रभावितं च कुलं प्रभो देवर्षयो मह्यं तुष्टां ज्ञां ह्या गमनेन वां भवन्तौ किल विश्वस्य जगतः कारणं परमवतीर्णाभिशांसमाय च भवाय च नहि भस्व वामिमा दृष्टो सुदो सुहृद्रोदग्नात्मनः समयो सर्वभूते सुभजन्त भजतोर्पितावाक्याप्यमृतं किमहं परमाणि वां वसोऽन्त्यनुग्रहो ये सपद्वीर्यन्युज्यते यत्तविजयतराजन्ततामर्पितमान् सत्यै सुगन्धिकसुमलिवर्णाविर्षितदा तथा तदौ ताभिः सुलङ्कृतपरितोपकृष्णरामवसानुकुच प्रताय तदुर्वर्तो वरान् सोवति प्रेचलां भक्तिवेश तस्मिन्नेव किलात्मकसेवदेशोवादमुदेशतयां परां तस्मै ब्रह्मतथाश्रयं चान्यवयवर्धिनीं बलवायुरसकान्तिं दशिकां साग्रजा सुस्ति श्रीमद्भागवते महापुराणे पारमश्यां संहितायां स्मस्कन्धे पूर्वार्धे पुरप्रवेशो नाम 140 श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने कृतक्लेशनाशाय ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। अथ द्विचत्वारिंशोऽध्यायः। श्रीशुक उवाच अथ व्रजन् राजपथेन माधव स्त्रियं गृहीताङ्गविलेपभाजनां विलोक्य कुब्जां युवतीं वराननां पप्रच्छ यान्तीं प्रहसनरसप्रदा का त्वं वरोचुर्वेदतो हारुलेपनं कस्याङ्गने वा कथयस्य साधुनः यय्यवयोरङ्गविलेपमुत्तमं श्रेयस्ततस्ते न चिरात् भविष्यति। रसैरन्ध्रुवाच दास्यस्म्यहं सुन्दरकंससम्मता त्रिवक्त्रनामायनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियं विना युवां कोऽन्यतमस्तदर्हति। रूपश्लेषमाधुर्य हसिताव्लापवीक्षितै दर्शितात्मा तौ सान्द्रभ्योरनुलेपनं तस्त्वाङ्गवराङ्गेण स्वर्णेतरशोभिना सम्प्राप्तप्रभागेन सुभातेऽनुरञ्जितौ प्रसन्नो भगवान् कुब्जां त्रिवक्त्रां त्रिचिराननां ऋज्वीं कर्जुमनश्चक्रे दर्शयन् दर्शने फलं पद्भ्याम् आक्रम्य प्रपदे द्व्यङ्गुल्ययुत्तान् पाणिना प्रगृह्य चुबुकेऽध्यात्मं वदनीनमदच्युतः। सा तदर्जनून् नासाङ्गी बृहच्छोणीपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रबुदोत्तमा ततो रूपगुणोद्धार्य सम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मरयन्ती जातर्हिच्छया हे वीरगृहं यामुनत्वां त्यक्तुमिहोत्सवे तयोन्मथतर्चित्ताय प्रसीद पुरुषर्षभा। एवं स्त्रिया याच्यमाना कृष्णो रामस्य पश्यता मुखं वीक्ष्यानुगानां च प्रहसंस्तामुवाच एष्यामि ते गृहं शुभ्रो पुंसामादिविकर्षणं साधितार्थो गृहाणां नापान्तानां त्वपरायणं विसर्ज्य माध्व्यावाण्या ताम्रजनकारगे वडिक्पथै नोपायन तम्बूलसगद्धैः साग्रजोर्जिता तद्दर्शनस्मरक्षोभादात्मानं दाविदन् स्त्रियः विस्रस्तवासा कबरवलयोख्यमूर्तया तदा पौरान् वृक्षमाने तदुषास्थानमच्युता तस्मिन् पृष्ठो दृश्येदनुरैद्र विवाद्भुतं पुरुषैर्भिगुप्तः मर्चितं परमर्धिवत् परिमाणोऽनुभिः कृष्णं प्रशय्य धनुराददे करेण वामे न सलीलमुद्रितं सज्जं च कृत्वा
निमिषेण पश्यतां नृणां विकृष्य प्रबभञ्जमध्यतो यथेक्षुदण्डं मदकर्युरुक्रमाः धनुषो भज्यमानस्य शब्दः खं रोदसी दिशा पूरयामास यं श्रुत्वा कंसस्त्रास्तमुपागता तक्षिणा सानुचरा कृता आत्तायिना रहितुकामा आवद्भिर्गृहीतां मध्यमामिति अततान्द्रभिप्रायन् लोक्यबलकेशवौ वृद्धौ धन्वन् आदाय सकले ताश्चक्रतो फलं च कस्य प्रहितं हत्वा शालां गान्धता निष्कम्यचेरुचेरतुर्हृष्टौ रीक्षप्रसम्पदा तयोस्तद्भुतमयं वीर्यं निशाम्य प्रवासिनः तेजः प्राकल्यं रूपं च वीर्ये बुधोत्तमौ तेर्विजितो स्वैरमादित्योत्समुतमादित्योस्तमुसे तद् समुपे ईवान् कृष्णरामौ वृतौ गोपैः पुराच्छकवटमयूतुः गोप्यो मुकुन्द विगमे विरहातुराया आशासतास सरिता मधुपुर्य भुवन् तत्पश्यतां पुरुषभूषणगात्रलक्ष्मी हेत्वेतरान्तु भजते कर्मयेनयं श्रीः अवनिग्रहाङ्गुलं भुक्त्वा क्षीरोपसोपचनम् उषस्तुष्टां सुखं ज्ञात्वा कस्यं कस्यस्तु दृशोभङ्गं रक्षणां सबलस्य च वृद्धं निशम्य गोविन्दा राम विक्रीडितं परम दीर्घप्रजागतोनिमित्तानि दुर्मति बहुनिचेष्टान्यथा मृत्योदरितकराणि च दर्शनं सुसरा प्रतिरूपे च सत्सुदीपतिज्योतिषां तथा चिदप्रतिशेषायं प्राणस्को सानुपस्मृतिवृक्षेषु सुपनादर्शनं प्रेतपशङ्कर्याणप्रसादनं यदयान्नदपाल्येकस्तैलाभ्यकोदिगमराण्यानि पुस्तेतं भुवानीश्वर स्वप्नजागृतानि च पश्यन्मरणस्वन्त्रो तेद्रालिपे जगते च लिद्रां देवे च चिन्तयाविष्टायं चकोरपि श्रूये चातभिसमुत्थिते कारयामस वै कंसो मल्लक्रीडामो समानच्चुकुर्सारगं दूर्यभेर्यसगजगिरे मश्चालञ्च कृता सर्गपताका चैलतोरणैरेस्ते शुभो राजन्पदा वृक्षत्रपुरोगमात्संविशो राजान्नश्च कृतासनाः कंसाप्रहितो माति राजमञ्च उपाविशत् मण्डैरसोदमध्यसोर्धेन बुधीयता वामदिनेषु मल्ल तारोत्तरेषु च मल्लास्फलङ्कृताः त्रिब्धासुबाध्या समाविशन् चाणोर्वृष्टिकाः कूडलाः सलस्तोषल एव च त आसे दुरुपस्थानं बलकुवातिपृष्ठिता निकोपाधिपोपा भोजराजसमाहुता निवेदितोपायनास्तैकस्मिन् मञ्च आविशन् स्वस्ति श्रीमद्भागवते महापुराणे पारमस्यां संहितायां दशमस्कन्धे पूर्वार्धे पल्लरङ्गोपवर्णं नाम द्विचत्वारिंशोत्सवः श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ओं नमो भगवते वासुदेवाय अथ चतुश्चत्वारिंशोत्सवाश्चुवाच एवं चरित्रसङ्कल्पो भगवान् मधुसूदन आस्वादातचारुणं मुष्टिकं रोढिसुतास्ताभ्यामस्तयोर्बद्ध्वा पद्भ्यामेव च पादयोपचर्कर्षोस्तरण्योर्यं प्रसयभजिगीषातत्नि अरत्नि द्वे अरजभ्यां जानुभ्यां च जानुनिरशिरः कृष्णोर्सोत्सावत्नो भजगनतो न परिव्राणवेक्षित परिराभवात्मनि उत्सर्पाण सर्पणैश्चान्योन्यं प्रत्यवृन्दतां मुक्षाम्ने चालिनी स्थावनिरपि परस्परं जिगीषन्तापपक्षकरपरात्मना तलबलतमलायुतुब्धं समेतास्वस्तौ च स्पर्शनं राजन् सानकं मृदुसा मान्त्यं महातर्मैसां सभा राजसभात्स्नामिलमलतुदं युराज्ञो विनच्छति पश्यता क्व वज्रसार सर्वांगो मल्लौ शैलेन्द्रमस्य नौको चाति कुमारंगो केशरो नाप्तयानो धर्मे पतिकरे यासे समाजस्ध्रुवं समेत भवेत् तत्र धर्म समुद्रष्टयं स्त्रियं करिचित्रमां च प्रवेशत च पशुबधो सात्मनां अब्रुवन् विवरणन्दो नवरकल्पचमनसन्दे बलगा सर्वमय सदा कृष्ण सर्वनाम च विक्षतां समाप्तं पतमो शुभं भवे हिमनपस्य राम समुपमात्रं लोचुषं प्रतिभा रामरसं हासनं रसोभितं पुण्यामतप्रभुजभौरितलं लिङ्गौडा प्राणवसोवन चित्रमाल्या गापालयं सबलकण्वर्ष वेडुङ्गक्रीडे विक्रीडयाश्चति क्रीडत्र गिरीत्र रमाचितांग्रे वपेस्तमगिचरम स्वरूपम लावण्यसारमथो समोध्वनमनस्य सिद्ध्यं ऋग्विपन्तमनुसानुदं ध्रुवव्येकान्त भैविश्यं ईश्वरं या देवोधने वनने वतनोपले ब्रेकेङ्कताविरुतो क्षड मार्जनादवकयन्ति चेन्मरुक्तध्योस्तु कण्ठोदन्यावच स्त्रिय उरुक्रमचित्तयानाः प्रातभ्रजातव्रजत आश्वतश्च रासायं गोभिः समं कुण्डतयोस्य निशम्य वेणुं निर्गम्यन्तुर्मबलाः प्रतिपूरुपुण्या पश्यन्ति सस्मितमुखं सदयावलोकम्
एवं प्रभासमाश्वस्त्रोगेश्वर हरि चतुरम सत्रम अंतमन चक्रे भगवान भरत सभा सभया सक्रिया श्रुत्वा प्रश्ने सुजापुरात मृंदबंत पियतां पुत्रयोरबधबलम तैस्तरिणुद्वैरच्यते रुयुधादिनान्वयं तथैव बलिमुष्टवद्वातृस्वातिनिष्पैसुनिष्ठुरैरान्द्रो भजमानङ्गो मुरुगलान् विवापः ससेन विगुत्पातपुष्टिकृतकरा भूपन्त वसुदेव कृतो वक्षस्य बाधता नाचलत् तत्प्रहण बाला हत इव दिवाबालोनग्रे चारणं बहु ब्रह्मनिरिपुष्टे बोधयामसतशाचेण जीवितं वस्त्र विश्वस्ताकल्पके सस्त्रिगिद्ध इन्द्रध्वज पिवातत्विषमुष्का पुष्टं स्वामुष्ट्याभियतेन च वै मिलवत्रेण विलनातलेन तलेनावितो वृषम्भवेतः सरुद्रिवन् मुद्वान् मुकुतोदितपिशुपोतोपरिवसस्य विवान्द्रिका इवान्द्रिपा तत कोटपरिप्राप्तुं रामप्रतामनबुलिल्याल्याजनाभसमोष्टमण्यात्रैव यैः इस्लां कृष्णपदाप्रशीर्षका भावनिपेतुराजन् मुटिके कुष्ठे तलेव तुलसिके समृद्धुर्मला सर्वे प्राणमरीषः कोपान् वेशान् कृष्य तैः संसृज्य विरह ज्योतबाजपान सुतुर्ये सुबलगन्धस्तु बलगन्तौ रोनतु पुरौ जनाभृजसो सर्वे कर्मणानां कृष्णोदिते कंस विमुख्या विप्रमुख्या साधवा साधु साध्विते हृदे सुमल्लवर्षोत्रे सुवाच्य पुरुषराजनिवारे वत्सुयाणिवाक्यं निवाच निसारित वसुदेवत्मरुपुरान्तरूपानं त्रिमतिं च वसुदेवस्य दिवस्तुतिर्मेधान्यस्ता समधुवस्वदकुशेन पिता सानुगः सानुगः परापरक्षवा वेक्वं कथमाने वै कंसे प्रकृतो लग्गी गोमत्य तरसा मंच मंच सच सगृहे सो मंच मारुहत तामांशमालुकं तुमाने शासनम स्वे सवसता सगृहे सोच मनमणितं खटुबाणि मृचन्दमाश्रिनं चेता दक्षिणमभ्यं वङ्गरे समग्रे दुर्शितोग्रं नितोरगं दाक्षपुत्रं सय्य प्रक्रिय केसे चुलत् क्रीटं निपात्रिङ्गोपरि दुग्मङ्गात् सुवृष्टा समब्जनापात् विश्वासयात्मतन् प्रजयतं ऋषिकः सबूम हिमे देवं निजगतो विपश्यता आयत सप्तस्मात्